प्रिय भक्तों, कहा जाता है कि सूर्यदेव जगत की आत्मा है, क्योंकि इस पृथ्वी लोक का जीवन सूर्य से ही है। सूर्य को ही सर्वमान्य सत्य कहा गया है। जगत के कर्ता धर्ता भी भगवान सूर्य को ही माना गया है। प्रिय भक्तों, सूर्य उपनिषद में भगवान सूर्य देव को ही संपूर्ण जगत की उत्पत्ति का एकमात्र कारण निरूपित किया गया है। प्रिय भक्तों, ऐसी मान्यता है कि अगर रविवार के दिन सूर्य देव की पूजा आराधना व सूर्य देव के मंत्रों का जाप या श्रवण किया जाए तो बहुत जल्दी भक्त की सभी मनोकामनाएं पूर्ण हो जाती है। अगर आप बीमारी से बहुत परेशान हैं, इलाज करवाकर परेशान हैं, प्रतिवर्ष इलाज में लाखों रुपए खर्च हो जाते हैं, या फिर धंधा व्यवसाय नहीं चल रहा है, कोर्ट कचहरी से मुक्ति चाहते हैं, तो आज हम आपको सूर्य देव जी का एक ऐसा गुप्त चमत्कारी मंत्र सुनाने वाले हैं। यह मंत्र इतना शक्तिशाली है कि ये आपकी सभी मनोकामनाएं बहुत जल्दी सूर्यदेव पूर्ण कर देते हैं। इस मंत्र से सूर्यदेव बहुत जल्दी प्रसन्न हो जाते हैं। ऐसी मान्यता है कि अगर कोई भक्त लगातार 9 रविवार व्रत रखकर सूर्यदेव के इस मंत्र का जाप या श्रवण करता है, उसकी सभी मनोकामनाएं तत्काल पूर्ण हो जाती है। उस भक्त का जीवन सुखी और संपन्न रहता है। जो भी भक्त प्रतिदिन सच्चे मन से सूर्य देव के इस मंत्र का जाप या श्रवण करता है, वह इस लोक में सभी सुखों को भोग कर अंत में देवलोक को प्राप्त होता है। प्रिय भक्तों, आइए सच्चे मन से सूर्य देव का यह गुप्त मंत्र पूरा एक माला या 108 बार सुन लेते हैं। यदि आपको वीडियो पसंद आए तो कृपया करके इसे लाइक, शेयर और हमारे चैनल लॉर्ड्स ऑफ चालीसा को सब्सक्राइब जरूर करें। कमेंट में जय सूर्यदेव लिखकर अपनी उपस्थिति दिखाइएगा। तो शुरू करते हैं। जय सूर्यदेव, हर हर महादेव। सूर्यदेव का महामंत्र इस प्रकार है। सूर्य रक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं। लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशंगः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके ददाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाम्बाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वशाङ्गाः सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोजपत्रके दधाति यः करे तस्य वशं सर्वसिद्धयः।